देव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद्भागवत सप्तम स्कंधे अथ अष्टमो अध्यायः। श्री नारद उवाच। अथ दैत्यसुताः सर्वे श्रुत्वा तदनुवर्णितं जग्रहुर्निर्वद्य त्वान्नैव गुर्वनुशिक्षितम्। अथाचार्यसुतस्तेषां बुद्धिमेकान्तसंस्थिताम् आलक्ष्य भीतस्त्वरितो राज्ञ आवेदयद् यथा। श्रुत्वा तत्प्रियं दैत्यो दुस्सहं तनयानयं कोपावेशचलद्गात्रः पुत्रं हन्तुमनुदधे। क्षिप्त्वा परुषया वाचा प्रहरादमतदर्हणम् आहेक्षुमाणः पापेन तिरश्चीनेन चक्षुषा प्रश्रयावनतं दान्तं बद्धाञ्जलिमवस्थितं सर्पः पदाहत इव श्वसन् प्रकृतिदारुणः। हे दुर्विनीतमन्दात्मन् कुलभेदकराधम स्तब्धं मच्छासनोद्धूतं नेष्यते त्वाद्ययमक्षयम्। क्रोधस्य यस्य कम्पन्ते त्रयो लोकाः सहेश्वराः तस्य मे भीतवन्मूढ शासनं किं बलोत्यस्गाः। श्री प्रह्लाद उवाच। न केवलं मे भवतश्च राजन् सा वै बलं बलिनां चापरेषां परे वरेमि स्थिरजङ्गमाये ब्रह्मादयो येन वशं प्रणीताः स ईश्वरः काल उरुक्रमोऽसा वोजः सह सत्त्वबलेन्द्रियात्मा स एव विश्वं परमः स्वशक्तिभिः सृजत्यवत्यति गुणत्रयेशः। जह्यासुरं भावमिमं त्वमात्मनः समं मनोधत्सो न सन्ति विद्विषः ऋते जितादात्मन् उत्पतस्थितात् तद्धेह्यनन्तस्य महत् समर्हणं। दस्युन्पुरासन् विजित्य लुम्पतो मन्यन्त एके स्वजितादिशो दश जितात्मनोज्ञस्य समस्य देहिनां साधोः स्वमोह प्रभवाः कुतः परे। श्री हिरण्यकशिपुरुवाच। व्यक्तं त्वं मर्तुकामोऽसि योतिमात्रं विकथसे मुमूर्षूणां हि मदात्मन् ननुषुर्विप्लवा गिरः। यस्त्वया मन्दभाग्योक्तो मदन्यो जगदीश्वरः क्वासौ यदि स सर्वत्र कस्मात् स्तम्भेन दृश्यते। सोऽहं विकथमानस्य शिरः कायात् धरामि ते गोपायेत हरस्त्वाद्य यस्ते शरणमीप्सितम्। एवं दुरक्तैर्मुहुर्दयन्नृषा श्रुतं महाभागवतं महाशुरः खड्गं प्रगृह्योत्पतितो वरासनात् स्तम्भं तताडाति बलः स्वमुष्टिना तदैव तस्मिन्निनदोति भीषणो बभूव येनाण्डकटाहमस्फुटत् यं वै स्वधिष्णुयोपगतं त्वजादयः श्रुत्वा स्वधामाप्यमङ्गमेनिरे सविक्रमन् पुत्रवधेप्सुरोजसा निशम्य निर्ह्रादं पूर्वमद्भुतम् अन्तः सभायां न ददर्श तत्पदं वितत्र सूर्येण सुरारियूथपाः। सत्यं विधातुं निजभृत्ये भाषितं व्याप्तिं च भूतेष्वखिलेषु चात्मनः अदृश्यतात्यद्भुत रूपम् उद्वहन् स्तम्भे सभायां न मृगं न मानुषं ससत्त्वमेनं परितोऽपि पश्यन्
स्तम्भस्य मध्यादनुनिर्जिहानं नायं मृगो नापि नरो विचित्रम् अहो किमेतन्मृगेन्द्ररूपं मीमांसमानस्य समुत्थितो घृतो नृसिंहरूपस्तदलं भयानकं प्रतप्तचामीकरचण्डलोचनं स्फुरत्सटाकेसरजृम्भिताननम् करालदृष्टं करालबालचञ्चल करालदृष्टं करवालचञ्चल क्षुरान्तजिह्वं भ्रगुटिमुखोल्बणं स्तब्धोर्ध्वकर्णं गिरिकन्दराद्भुत व्यात्तास्य नाशं हनुभेदभीषणं दिविस्पृशत्कायं दीर्घपीवर ग्रीवोरुवक्षः स्थलमल्पमध्यमं चन्द्रांशुगौरैश्छुरितं तनूरुहैर्विश्वग्भुजानीकशतं नखायुधं दुराशतं सर्वनिजेतरायुध प्रवेकविद्रावितदैत्यदानवं प्रायेण मेयं हरिणोरुमायिना वधः स्मृतोऽनेन समुद्यतेन किम् एवं ब्रुवंस्त्वभ्यपतद्गदायुधो नदन् नृसिंहं प्रति दैत्यकुञ्जरः अलक्षितोऽग्नौ पतितः पतङ्गमो यथा नृसिंहौ जसिषोऽसुरस्तदा न तद्विचित्रं खलु सत्त्वधामनि स्वतेजसायोऽनुपुरापिवत्तमः ततो विपद्यावहनन् महाशुरो रुषा नृसिंहं गदयोरुवेगया तं विक्रमन्तं शगदं गदाधरो महोरगं तार्क्ष्यसुतो यथा गृहीत शतस्य हस्तोत्कलितस्तदात्सुरो विक्रीडतो यद्पदहिर्गरुत्मतः असाध्वमन्यन्त हतौ कशोमरा घनच्छदा भारत सर्वधिष्ण्यपाः तं मन्यमानो निजवीर्ये शङ्कितं यद्धस्तमुक्तो नृहरिं महाशुरः पुनस्तमासज्जत खड्गचर्मणि प्रगृह्य वेगेन जितश्रमो मृधे तं स्वेन वेगं शतचन्द्रवर्तमभिश्चरन्तमच्छिद्रमुपर्यधो हरिः कृत्वाट्टहासं खर्मुत्स्वनोल्बणं निमीलिताक्षं जगृहे महाजवः विश्वक्स्फुरन्तं गृह्णातुरं हरिर्व्यालो यथाखुं कुलिशाक्षतत्वचं द्वारयोरापात्य ददार लीलया नखैर्यथा हिं गरुणो महाविशं संरम्भदुष्प्रेक्ष्य कराललोचनो व्यात्ताननान्तं विलिहन् स्वजिह्वया अस्रग्लवाक्तारुणकेशराननो यथान्त्रमाले द्विपहत्यया हरिः नखाङ्कुरोत्पाटितहृत्सरोरुहं विसृज्य तस्यानुचरानुदायुधान् अहं समन्तान्नखस्त्रपार्ष्णिभिः दोर्दण्डयूथोऽनुपथान् सहस्रशः शटावधूता जलदाः परापतन् ग्राहाश्च तद्दृष्टिविमुष्टरोचिषः अम्भोधयः श्वासहता विचुक्षुभुः निर्ह्रादभीता दिग्भा विचुक्रुषुः ध्योस्तत्सटोत्क्षिप्त विमानशङ्कुला प्रोत्सर्पतक्षमा च पदातिपीडिता शैलाः समुत्पेतुर्मुष्य रंहसा तत्तेजसाखं ककुभो नरेजिरे ततः सभायाम् उपविष्टमुत्तमे नृपासने संभृततेजसं विभुम् अलक्षितद्वैरथमत्यमर्षणं प्रचण्डवक्त्रं न बभाज कश्चन निशम्य लोकत्रयमस्तकज्वरं
तमादिदैत्यं हरिणा हतं रथे प्रहर्षवेगोत्कलिताननामुहुः प्रसूनवर्षैर्बभ्रशुः शूरस्त्रियः तदा विमानबलिभिर्नभस्थलं दिद्रक्षतां सङ्कुलमाशनाकिनां शूरान्कादुन्दुभ्योऽथ जघ्निरे गन्धर्वमुख्याननृतुर्जगुः स्त्रियः तत्रोपव्रज्य विबुधा ब्रह्मोन्द्रगिरिशादयः ऋषयः पितरः सिद्धा विद्याधर्महोरगाः मनवः प्रजानां पतयो गन्धर्वाप्सरचारणाः यक्षाः किं पुरुषास्तात् बेतालाः सिद्धकिन्नराः ते विष्णुर्पार्षदा सर्वे सुनन्दकुमुदादयः मूर्ध्नि बद्धाञ्जलिपुटा आसीन ते वृतेजसम् ईडिरे नरशार्दूलं नातिदूरचराः पृथक्। श्री ब्रह्मोवाच नतोऽस्म्यनन्ताय दुरन्तशक्तये विचित्रवीर्याय पवित्रकर्मणे विश्वस्य सर्गस्थितिसंयमान् गुणैः स्वलीलया सन्दधते व्ययात्मने। श्री रुद्र उवाच कोपकालो युगान्तस्ते हतोऽयं सुरोल्पकः तत्सुतं पाह्युपश्रुतं भक्तं ते भक्तवत्सल। श्री इंद्र उवाच प्रत्यानीताः परं भवता त्रायता नः स्वभागा दैत्याक्रान्तं हृदयकमलं त्वद्ग्रहं प्रत्यबोधे कालग्रस्तं कियदिदमहो नाथ शुश्रूषतां ते मुक्तिस्तेषां नहि बहुमता नारसिंहापरैः किं। ऋषया ऊचु त्वं नस्तपः परमाथ यदात्मतेजो येनेदम् आदिपुरुषात्मगतं ससर्ज तद्विप्रलुप्तममुनाद्य शरण्यपाल रक्षागृहीत वपुषा पुनरन्वमस्थाः। पितर ऊचुः श्राद्धानि नोधि बुभुजो प्रसभं तनूजैर्दत्तानि तीर्थसमये पिबत तिलाम्बु तस्योदरान्नखविदीर्णपवादय आर्छत तस्मै नमो नृहरैखिल धर्मगोप्त्रे। सिद्धा ऊचुः यो नो गतिं योगसिद्धां साधुराहारशीदयोगतपोबलेन ननादर्पं तं नखैर्निर्ददार तस्मै तुभ्यं प्रणताः स्मो नृसिंहः। विद्याधरा ऊचुः विद्यां पृथग्धारयणानुराधां न्यषेधदज्ञो बलवीर्यद्रप्तः स येन शङ्खे पशुबद्धतस्तं माया नृसिंहं प्रणताः स्म नित्यं। नागा ऊचुः येन पापेन रत्नानि स्त्रीरत्नानि हृतानि नः तद्वक्षः पाटनेनाशां दत्तानन्द नमोऽस्तु ते। मनव ऊचु मनवो वयं तौ निदेशकारिणो दितिजेन देव परिभूतसेतवः भवता खलः स उपसंहृतः प्रभो करवाम ते किमनुषाधिकिङ्करान्। प्रजापतये ऊचुः प्रजेशां वयं ते परेशाभिसृष्टा नयेन प्रजा वैसृजामो निषिद्धाः सयेस्त्वया भिन्नवक्षानुशेते जगन्मङ्गलं सत्त्वमूर्तेऽवतारः। गन्धर्वा ऊचु वयं विभूते नटनाट्यगायका येनात्मसावीर्ये बलौजसा कृताः स एष नीतो भवता दशामि मां किमुपथस्थः कुशलाय कल्पते। चारणा ऊचुः हरे तवाङ्घ्रिपङ्कजं भवापवर्गमाश्रिताः यदेष साधुरक्षयस्
त्वयासुरः समापितः। यक्षा ऊचुः वयमनुचरमुख्याः कर्मभिस्ते मनुज्ञैः त एव दितिश्रुतेन प्रापिता बाहकत्वं स तु जनपरितापं तत्कृतं जानता ते नरहर उपनीतः पञ्चतां पञ्चविंश। किं पुरुषा ऊचुः वयं किं पुरुषास्त्वं तु महापुरुष ईश्वरः अयं कुपुरुषो नष्टो धिक्कृतः साधुभिर्यदा। वैतालिका ऊचु सभासु क्षत्रेषु तवामलं यशो गीत्वा सपर्यां लभते गीत्वा सपर्यां महती लभामहे यस्तां व्यनैषीद वृषमेष दुर्जनो दिष्ट्या हतस्ते भगवन् यथामयः। किन्नरा ऊचुः वयमीश किन्नरगणास्तवानुगादितिजेन विष्टे ममुनानुकारिताः भवता हरे सा व्रजिनोवसादितो नरसिंहनाथ विभवाय नो भव। विष्णुपार्षदा ऊचुः अद्यैतद्धिर्नररूपमद्भुतं ते दृष्टं नः शरणद सर्वलोकशर्म सोऽयं ते विधिकर ईश विप्रसप्त स्तस्येदं निधमनुग्रहाय विद्मः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते दैत्यराजवधे नरसिंहस्तवो नामाष्टमोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पये।